श्री गणेशाय नमः श्री सरस्वती वेद पुरुषाय नमः गणनाथ सरस्वती रविशुक्र बृहस्पति पंचयता संस्मर निधवाणी प्रवर्त हर ओं

वतिरनमिवा अयक्ष्ममा वस्तेन ईशतम घसग्गुंसौ ध्रुवा अस्मिन् गौपतौ स्या नस्य वसौः पवितरमसि दियौ रसि प्रथिव्यासी मा से घर्मौ सिविश्वसि परमेण धाम्ना दृग्ं हस्वमा ते जज्ञपतिर्बरिखी बसो पवितरमशी शतधारं बसोः पवितरमसि सहस्रधारं देवस्तुवा सविता पुना तु बसोः पवितरेण शतधा रेण कामधुक्षः स विश्वयोः स विश्वकर्मा सा विश्वधायाः इन्द्रस्यत्वा भागं रक्षौ। रक्ष अगने प्रभात पाते प्रभां चारिखिया बेतच्चकेयांतन मेरा ध्याताम मा मे सतियामुपيمي कस्तवा जो नक्ते सत्वा जो नक्ते कसमयत्वा जुनक्ति तस्मै त्वा जुनक्ति कर्मणे वाम्बेखाय बम्मा प्रतुष्टों रक्षाः प्रतुष्टा अरातयो निष्टप्तग्रों रक्षो निष्टप्ता अरातयः दुर्बंधारिक्षामन्वे मी धूरा से धूर्बा धूर्बंधान धूर्बा तान जोषमान धूर्बा ते धूर्बा महा देवा नामा

दयाम्य उपस्थेग्ने सव्यगं रक्ष पवितरे स्थौ वैष्ण्यौषवितुर्वाः प्रसव उत्पो नाम्य छिदरे न ना पवितरेण सूर्यस्य रश्मेभिः देवीरापो अग्रे भुवो अग्रे पूवो ग्र इममदीयजन्यं नयताग्रे जज्ञपजन्यपति शुद्धातुं जन्यपतिं देवयुवा जुक्मा इन्द्रौ भ्रेणीतभृत्रतूर्जे जूयमींद्रमृणे ध्वं वृत्रतूर्जे प्रोक्षितास्थ अग्नये त्वा जुष्टां प्रोक्षा व्यग्ने खोमाभ्यां त्वा जुष्टां प्रोक्षामि दैव्याय कर्मणे सुन्दध्वं

सिनस्पत स इदेभ्यो हिहिश मे खूषि श्व ह विकृदे हविक्रेदे विकृदे कुक्कुटों से मदुजिह मूर्ज मतया वय सङ्घातगों सङ्घातं ये क्मबरेखा वृद्धमसि प्रतितो वा वरेखा वृद्धं वेतु परा पूतगों रक्षाः परा पूता आरातयौ सहतग्गों रक्षौ बा यर्पो विविणक्तो देवो वाह चविता हिरण्यपानेः प्रति गृभणाक छिदरेण पाणिना दृष्टे रस्यपाग्ने अग्ने मा सीधा धा दुवम से प्रेदवी दृगु अ ब्रह्मवनिवा क्षत्रविषा तवन्ुप दधा त्रिव्यस्य बधय अग्ने ब्रह्म कृपणे क्वरुण से तरीक्षु अब्रह्मवनित्वा क्षत्र॑वनिषजा तवन्युपदधा मिभ्रातृव्यस्य बधाय धर्त्रहमासि दे॒वान् दृग्ं हब्रह्मवनित्वा क्षत्र॒वनिषजा तवन्युपदधा मिभ्रातृव्यस्य बधाय विस्वा भ्यस्तवासा भ्य उपदधा मी चेतस्तोर्ध्वर्चितो भेगुणा मङ्गिरासा तपसा तद्यधवाम शरणास्य रक्षो वधुता आराताय द्वितीया स्त्वग्सि प्रतित्व दितिर्भेतु दिखणासि पर्वते प्रतित्वा द्वितीया स्त्वग् तु दिवस्कम्भनि रसि दिखणासि पार्वते प्रतित्वा पर्वते धां नमसि धेनो हि देवान्प्राणा यद्वो दानायत्वा व्यानयत्वा दीर्घमनुप्रसीतिमा युखे धां देवो वाह सविता हिरण्यपाणिः प्रतिगृह्णा न पाणिना चक्षुखे महीना पयोसे दिवसु प्रसवे स्वे नौ बाहुभ्यां हस्ता पूषण हस्ताभ्या संभपामि समाप स मोखधयो रसेना सगुं रैवतिर्जगतिभिः पृच्यन्तागुषां मधुमतिर्मधुमतिभिः प्रचयन्ताम् जनयति यैत्वा सञ्जौ मेदमग्नेदमग्नि खो मायोरी केतवा घर माओ से विसवा युरु प्राथा रूते जन्यापते हे प्राथता मग्नस्थे त्वचंभा हिगुंचे देवस्तवा सविता श्रापाया तुप्पारे किस्ते धीनाके

प्रसवे स्वेनौर बाहुभ्यां पूषनौ हस्ताभ्यां मा आदादे ध्वरक्रेतम देवे भ्यां इंद्रस्य बा हूरसे दक्षिणा सहस्रभृष्टे हिशतातेजा बायोरसे तिग्मातेजा विकतो बधाः पृथिवी देवाया जन्यो खद्यास्ते मूलम माहिगुंग सेकम प्रजंगच्छा गोष्ठानम बरेखतु ते द्योर बधा नदी वसविता परमस्यम प्रेतिव्या गूशाते नपासैर्ज्यो स्मान्देस्ति चभयं भयं मातौ मामौकौ अपाररुम पृथ्वीये देवयजना द्वतियासाम् प्राजं गच्छ तु ते द्यौर्बधा न परमस्यां पृथिव्या घुषते न पासैर्योष्मान् द्वेष्टिजं च भयं दिक्मस्तमतो मामौक अररो दिवं मा पप्तो द्रप्सस्ते द्यामस्कन्द्रजं गच्छ गोष्ठानं भरेखतु ते द्यौर्बधानसवितः परमस्यां पृथिव्या घुषते न पासैर्योऽस्मान् दिष्टिजं च भयं गायत्रे नत्वा परिगृह्णामि त्रैष्टुभे नत्वा छन्दसा परिगृह्णा मे जागते नत्वा छन्दसा परिगृह्णामि सूक्ष्मा चासि शिवा चाशिष्यो न चासि सुखदा च सूर्यस्वती च सिपयस्वती च पुरा क्रूरस्य विश्रेपो विरप्सिन्नु दद यपृथि॒वीं जी॒वधनुम्मा धिष्ठामुरासो अनुदिष्य यजन्ते प्रोक्षणिरासाद्वयद्विकतौ बधोषि प्रतिष्टगो रक्षाः प्रतिष्टा अरातयो निष्ट॒प्त रक्षो निष्टप्ता अरतयः अनिशितो शैषपतन छिद्वा जिनन्त्वा वाजै ध्यायै समार्ज्मि प्रतिष्ठों रक्षः प्रतिष्टा निष्ठप्तगों रक्षो निष्ठप्ता आराधया अनिषिता सिसपतनाचिदुवा येनेन तवा बाजे ध्याजे समार्जमी अदित्ये राशना से विष्णुर्बेठो सूर्ये तवा दबधे चक्षूखाव पस्यामि अग्निरज्भासे सोर्देवेभ्य धाम्ने धाम्ने मे भवाय या जोखे याजुखे सर्वे तुस्तवा प्रसव उत्तुपोन मचदरेण पवितरेण सूर्ज्यस्य रस्मेभे सवे दुर्बा प्रसव उत्तपूर्ण व्यचिदरेण पवितरे न सूर्य से रश्मि तेजोशी शुक्रमशम से मनासी प्रिय देवा मना धृष्टम देवयजनमसी हरिः ॐ